अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। बांग्लादेशे मोहम्मद यूनुस इत्येषः सम्भालितवान् देशस्य नेतृत्वं। राष्ट्रपतिना कृतः आन्दोलनकारी छात्राणां नेतृभिः समं संवादः। तत्र पूर्वविदेशमन्त्री अपि अस्ति निग्रहणे। तावत् भारतं निजराजनयिकमाध्यमेन भारतीयनागरिकैः समं साधयति सम्पर्कम्। संसदः द्वयोः सदनयोः महत्वपूर्णानि विधायि कार्याणि सूचीबद्धानि। लोकसभायां वित्तविधेयकं तावत् राज्यसभायां विनियोगविधेयकं पारितं स्यात् इति विषये भवेत् चर्चा। हस्तवेमादिक्षेत्रे योगदानाय 10म राष्ट्रिय हस्तवेम दिवसावसरे उपराष्ट्रपतिः प्रदास्यति पुरस्कारान्। देशस्य अनेकभागेषु विभिन्नानां समारोहाणां जायमानम् आयोजनम्। केजरीवाल इत्येतस्य कारागृहात् मुक्तिं विरुध्य प्रवर्तननिदेशालयेन पञ्जीकृतां याचिकामालक्ष्य अद्य उच्चन्यायालये भवेत् वादश्रवणम्। प्रवर्तननिदेशालयेन अवरन्यायालयस्य निर्णयं विरुध्य पञ्जीकृता आसीत् याचिका। अथ क्रीडावार्तायां पेरिस् ओलम्पिक इति प्रतियोगितायां भारतीय महिला मल्लक्रीडिका विनेश फोगाट इत्येषा रचितवती इतिहासं। भव्यप्रदर्शनेन समं निर्णायकचक्रे प्राप्तवती स्थानं। तावत् मल्लक्रीडिकायाः निर्णायकद्वन्द्वे प्राप्तवती सा प्रथमा भारतीय महिला मल्लक्रीडिका संवृत्ता। साम्प्रतं वार्ताः विस्तरेण श्रूयन्ताम्। बांग्लादेशः राजनीतिपराम् अस्थिरताम् अवसादं च सम्मुखीकरोति। नोबेल पुरस्कार विजेता मोहम्मद यूनुस इत्येषः बांग्लादेशस्य अन्तरिम प्रशासनाय नेतृत्वेन नियुक्तः अस्ति। स्थानीय सञ्चारमाध्यमानाम् अनुसारं बांग्लादेशस्य राष्ट्रपतिः मोहम्मद शहाबुद्दीन इत्येषः छात्रनेतृभिः अथ सैन्यत्रयस्य सेवाप्रमुखैः सह उपवेशनं कृत्वा मोहम्मद यूनुस इत्येतम् एतस्मिन् पदे नियुक्तवान्। इतः पूर्वं मंगलवासरे एव बांग्लादेशस्य संसदः निरस्तीकरणं जातम् आसीत्। 2006-वर्षे लक्षाधिकलोकानां निर्धनोन्मूलनपरे कार्ये विशेषभूमिकायै मोहम्मद यूनुस इत्येतस्मै नोबेल शान्तिपुरस्कारः प्रदत्तः आसीत्। तत्रैव संयुक्तराज्यामेरिकीयः विदेशमन्त्री एंटनी ब्लिंकन इत्यसौ अपि बांग्लादेशे अन्तरिम प्रशासननिर्मितिम् आलक्ष्य कथनं प्रकाशितवान्। असौ उक्तवान् यत् अन्तरिम प्रशासनद्वारा स्वीकरिष्यमाण निर्णयेषु लोकतान्त्रिकसिद्धान्तानां सम्मानं भवितव्यम् अथ विधिपूर्वकं शासनं सततं प्रवर्तनीयम्। बांग्लादेशस्य परिस्थितिः अवलोक्य विश्व हिन्दू परिषदा तत्र निवसतां हिन्दू सिख धर्मावलम्बिनाम् अल्पसंख्यकानां सुरक्षायै चिन्ता प्रकटिता अस्ति। विश्व हिन्दू परिषदः अन्ताराष्ट्रियः अध्यक्षः आलोककुमारः उक्तवान् यत् आन्दोलनसमये तत्र अल्पसंख्यकानां पूजास्थलानि गुरुद्वाराणि च नष्टीकृतानि। एतस्यां स्थितौ अल्पसंख्यकानां हितसंरक्षणाय सर्वैरपि कार्याचरणं करणीयम् इति। माइनॉरिटीज का जीवन, सम्मान और संपत्ति सुरक्षित नहीं है और इसलिए मैंने वर्ल्ड कम्युनिटी से कहा कि वो इसमें इंटरवीन करके बांग्लादेश पर नॉर्मलिटी लौटे, इसका प्रयत्न करें। मैंने भारत सरकार से कहा कि हर संभव कदम उठाएं कि वहाँ का हिंदू और बाकी माइनॉरिटी सुरक्षित रहें और ये भी कहा कि सीमाओं पर दोबारा से इसकी आड़ लेकर के बड़ा अतिक्रमण न हो सके, इसलिए सीमाओं को पक्का सील रखा जाए।
लोकसभायाम् अद्य ऐषमः वित्तविधेयकम् अवलम्ब्य अग्रिमचर्चा प्रस्ताविता अस्ति। विधेयकस्य अभ्युपगमनार्थमपि चर्चा भविष्यति। एतदेव आलक्ष्य चर्चा अग्रे सारयिष्यते। ध्येयं यत् गतदिने एतद्विधेयकं वित्तमन्त्रिपदासीना निर्मला सीतारमणवर्या चर्चायै लोकसभायाम् उपस्थापितवती आसीत्। अत्रान्तरे लोकसभायां विभिन्नैः विधायिकार्यैः सह प्रश्नकालावधौ विभिन्नमन्त्रालयानां पक्षतः प्रश्नाः भवेयुः। राज्यसभायां तावत् अद्य विनियोगविधेयके, जम्मूकश्मीरविनियोगविधेयके च चर्चा भवेत्। ततः च पुनः एतद्विधेयकं लोकसभायाम् उपस्थापितः भवेत्। लोकसभायां सोमवासरे विनियोगविधेयकं पारितं गतम् आसीत्। अद्य राष्ट्रियः हस्तवेम दिवसः अस्ति। प्रतिवर्षम् ऑगस्ट मासस्य 7 दिनाङ्के अयं दिवसः आचर्यते। दशम राष्ट्रिय हस्तवेम दिवसावसरे अद्य विशेषकार्यक्रमः अस्ति, यत्र हस्तवेमादिक्षेत्रे योगदानाय उपराष्ट्रपतिः पुरस्कारान् प्रदद्यात्। देशस्य अनेकभागेषु विभिन्नानि आयोजनानि अत्रावसरे संकल्पितानि सन्ति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य फिजीति देशे श्री शिव सुब्रह्मण्यं स्वामीति मन्दिरे पूजाम् अनुष्ठितवती। ततः अनन्तरं सा न्यूजीलैंड देशं प्रति प्रस्थानं कुर्यात्। ध्येयं यत् श्री शिव सुब्रह्मण्यं स्वामीति मन्दिरं नाडी नदीं निकषा स्थितम् अस्ति। दक्षिणवर्ति गोलार्धे स्थितम् एतत् तत्रत्यं सर्वाधिकं विशालं मन्दिरम् अस्ति, यद्धि भगवती मुरुगनाय समर्पितम् अस्ति। एतस्मिन् मन्दिरे पारम्परिक द्रविड वास्तुकलायाः अद्भुतं दृश्यं नयनगोचरी भवति। तावत् राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या गतदिने फिजीति देशस्य यात्रायाम् आसीत्। अत्रान्तरे सुवानगरे विशिष्टचिकित्सालय निर्माणार्थम् अथ भारतीयोच्चायोगस्य चान्सरीति विशिष्टभवनपरिसराय परियोजनास्थलगतानां विवरणपत्राणाम् आदानप्रदानं समाचरितवती। एतदतिरिच्य राष्ट्रपतिः राष्ट्रिययुद्धस्मारके अथ महात्मगान्धेः प्रतिमायां पुष्पाञ्जलिमपि समर्पयत्। इतः पूर्वं राष्ट्रपतिः फिजीति देशे निवसन्तं भारतीयं समुदायं सम्बोधितवती। अथ उक्तवती यत् फिजीति देशे सा परिवारवत् अनुभवति। भारतीयसमुदायेन सह संवादस्य अवसरं प्रदातुम् आयोजितं विशिष्टकार्यक्रमम् आलक्ष्य राष्ट्रपतिना फिजीति देशस्य प्रशासनं प्रति धन्यवादः ज्ञापितः। राष्ट्रपतिना भारतीयः समुदायः सम्बोधितः। अथ कथितं यत् प्रवासी भारतीयाः जगति सकारात्मकं परिवर्तनं समायान्ति इति सुखास्पदम् अस्ति। तावत् अत्रान्तरे एव राष्ट्रपतिना फिजीति देशस्य संसदपि सम्बोधिता। अथ देशद्वयस्य ऐतिहासिकसम्बन्धाः अपि वर्णिताः। राष्ट्रपतिपदासीनायै द्रौपदी मुर्मु वर्यायै तत्र फिजीति देशस्य सर्वोच्च नागरिकसम्मानं द कम्पेनियन् ऑफ द ऑर्डर ऑफ फिजी इत्येतं प्रदत्तं गतम्। अत्रान्तरे फिजीति देशस्य सर्वोच्च नागरिकसम्मानं प्राप्तवती राष्ट्रपतिपदासीना द्रौपदी मुर्मुः प्रसन्नतां प्रकटितवती। राष्ट्रपतये तत्र फिजीति गणराज्यस्य सैन्यबलेन गार्ड ऑफ ऑनर इति सम्मानं प्रदत्तम्। तत्रैव फिजीति देशस्य प्रधानमन्त्रिणः उपस्थितौ राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मुवर्यायाः पारम्परिकरीत्या स्वागतं समाचरितम्। राष्ट्रपतिना स्वागतसमारोहाय सर्वेभ्यः धन्यवादः प्रदत्तः। अथ परम्परारिक्थयोः संरक्षणार्थं फिजीति वासिनां प्रशंसा कृता। दिल्ली मदिरा नीति प्रकरणे केजरीवाल इत्येतस्य कारागृहात् मुक्तिं विरुध्य प्रवर्तननिदेशालयेन पञ्जीकृतां याचिकाम् आलक्ष्य अद्य उच्चन्यायालये वादश्रवणं भवेत्। प्रवर्तननिदेशालयेन अवरन्यायालयस्य निर्णयं विरुध्य पञ्जीकृता आसीत् एषा याचिका। तावत् वार्ता उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः द्विदिवसीये अयोध्या प्रवासे अस्ति। मंगलवासरस्य सायं अयोध्यानगरीं प्राप्तस्य मुख्यमन्त्रिणः स्थानीयैः जनप्रतिनिधिभिः भाजपा नेतृभिः च स्वागतं समाचरितम्।
तदनन्तरं मुख्यमंत्री योगी आदित्यनाथः हनुमानगढ़ी इत्यत्र प्राप्तवान्, यत्र असौ संकटमोचन हनुमतः दर्शनम् अकरोत्। मुख्यमंत्री योगी तत्र दर्शनं पूजनं च कृत्वा अयोध्यावासिनां श्रद्धालूनां च अभिवादनम् अकरोत्। तदनन्तरं मुख्यमंत्री योगी आदित्यनाथः श्रीराम जन्मभूमिं प्राप्य भगवतः श्रीरामस्य बालस्वरूपस्य दर्शनं कृतवान्। मुख्यमंत्री तत्रापि यथाविधानं दर्शनं पूजनं च कृत्वा समस्तनागरिकाणां सुखाय समृद्ध्यै च प्रार्थनाम् अकरोत्। असौ तत्र श्रीराम जन्मभूमि तीर्थक्षेत्रे प्रवर्तमानानां निर्माणकार्याणां प्रगतिम् अपि ज्ञातवान्। अनन्तरम् असौ एक्स इति जनसञ्चारमाध्यमे लिखितवान् यत् सनातनस्थानायाः केन्द्रे धर्मनगर्याम् अयोध्याधाम्नि रामलला इति प्रभोः श्रीरामस्य बालस्वरूपस्य दर्शनलाभं प्राप्तवान्। प्रभु श्रीरामस्य कृपा एव जीवनस्य आधाररूपा अस्ति। तेषाम् आशीर्वादेन सर्वेषां मनोकामनाः पूर्णाः सन्तु। उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः अयोध्यायाम् अधिकारिभिः सह अपि उपवेशनं कृतवान्। अथ असौ जनपदीयेषु विकासकार्येषु चर्चां कुर्वन् जनपदस्य विकासकार्याणां प्रगतेः समीक्षणमपि कृतवान्। ओलम्पिक प्रतियोगिता वार्तायां विनेश फोगाट इत्येषा इतिहासं रचितवती। ओलम्पिक प्रतियोगितायाः अन्त्यचक्रे प्रवेशकर्त्री सा प्रथम महिला मल्लक्रीडिका संवृत्ता। महिलावर्गे 50 किलोग्राम इत्यस्मिन् भारवर्गीयायाम् उपान्त्यचक्रीय स्पर्धायाम् असौ क्यूबा इत्येतस्य यूस्नेलिस लोपेज इत्येतां 0-5 इत्यङ्कान्तरालेन पराजितवती। एतस्याम् ओलम्पिक प्रतियोगितायां विनेश इत्येतस्याः क्रीडायात्रा उत्तमा प्रवर्तते। एतस्याः दृष्टिः अधुना स्वर्णपदकाय भवेत्। अद्य असौ स्वर्णपदकाय च क्रीडाङ्गणे अवतरेत्। अन्त्यचक्रे तावत् विनेशस्य क्रीडासामुख्यं संयुक्तराज्यामेरिकीय मल्लक्रीडिकया सारा एन् इत्यनया सह भवेत्। ध्यातव्यं यत् विनेशात् पूर्वं केवलं 2 पुरुषमल्लक्रीडकौ एव ओलम्पिक प्रतियोगितायाः अन्त्यचक्रं प्राप्तवन्तौ आस्ताम्। अथ पेरिस ओलम्पिक प्रतियोगितायामेव भारतीय महिला मल्लक्रीडिका विनेश फोगाट इत्येषा 50 किलोग्राम भारवर्गे अन्त्यचक्रीय स्पर्धायां स्थानम् अवाप्नोत्। विनेशः उपान्त्यचक्रीय स्पर्धायां क्यूबा देशस्य क्रीडिकां पराजितवती। तदीयायाम् एतस्याम् ऐतिहासिकविजयम् आलक्ष्य खेलमन्त्री मनसुख माण्डवियाः एक्स इति जनसञ्चारमाध्यमे वर्धापनवचांसि लिखितवान्। असौ अलिखत् यत् भव्यं प्रदर्शनं। पेरिस इत्यत्र ओलम्पिक प्रतियोगितायाम् उत्कृष्टप्रदर्शनाय विनेश फोगाट इत्येतस्यै शुभकामनाः। महिलावर्गे 50 किलोग्राम भारवर्गीय स्पर्धायाम् अधिगतेन जयेन भवत्याः स्थानं मञ्चे सुरक्षितं कृतम्। अन्तिमस्पर्धायै शुभकामनाः। तावत् भारतीया मल्लक्रीडिका विनेश फोगाट इत्येषा पेरिस ओलम्पिक प्रतियोगितायाः अन्तिमचक्रं यावत् प्राप्ता अस्ति इत्येतत् अभिज्ञाय समस्तदेशे उत्साहः अस्ति। एतस्मिन् अवसरे तदीयविजयम् आलक्ष्य चरखी दादरी इत्यत्र तस्याः कुटुम्बिनः परिजनाः च ग्रामे उत्सवम् आचरन्तः सन्ति। तत्रोपस्थिताः सर्वे अपि जनाः प्रसन्नाः सन्ति। अथ तेषां विश्वासः अस्ति यत् विनेशः भारताय स्वर्णपदकं समर्ज्य देशस्य मानवर्धनं कुर्यात् इति। एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।